येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। तर्हि 2082 इति तत्र सूत्रमस्ति। स्थानान्ताद् विभाषा सस्थानेति इति सूत्रं। तत्र स्थानान्ताद् विभाषा सस्थानेन इति चेत् इति सूत्रम्। तत्र सस्थानेन इत्युक्ते तुल्येन इत्यर्थः। सस्थानेन इत्युक्ते तुल्येन इत्यर्थः। सस्थानेन तुल्येन चेत् स्थानान्तम् अर्थवदित्यर्थः। तत्र मनोरमायां पश्यामः। सस्थान इत्यस्य विवरणं तुल्येन इति। सस्थानेन इत्यस्य विवरणमस्ति तुल्येन। यदा तुल्यं भवति, यदा पित्रा तत्र पित्रातुल्यः पितृस्थानीयः इत्यादि तत्र अर्थः भवति तुल्यार्थे सस्थानेन इति। तर्हि स्थानान्तात् इति सस्थानेन इत्यस्य यस्य पदस्य यस्य प्रातिपदिकस्य अन्ते तुल्यार्थकस्थानशब्दः भवति। तुल्यार्थकस्थानशब्दः भवति। तेन यदा स्थानेन इत्यस्य विवरणं तुल्येन इति शब्दात् अर्थवत् इति लभ्यते। अर्थात् सस्थानार्थे यद्भवति तत्र तुल्यरूपेण अर्थेन यदि स्थानान्तं शब्दस्वरूपम् अर्थवत् भवति तथा स्थानान्तात् छो वा स्यादिति सूत्रार्थः। मनोरमायां सूत्रार्थः दत्तः अस्ति। मनोरमायां सूत्रार्थः दत्तः अस्ति। तत्र एवमस्ति। सूत्रार्थम् एवं भवति। स्थानान्तप्रातिपदिकः तस्मात् च प्रत्ययः भवति विकल्पेन। यदि स्थानान्तशब्देन यदा तुल्य अर्थवान् भवति इति, अर्थात् यस्य अन्ते स्थानशब्दः अस्ति, यस्य शब्दस्य अन्ते स्थानशब्दः अस्ति तेन तुल्यं भवति चेत् इति अर्थः। तेन तुल्यं भवति। यदा पितृस्थानीयः इति शब्दः, तत्र पितृस्थान इति स्थानान्तशब्दः, तत्र पितृतुल्य इत्यर्थे पितृस्थान इति अर्थः भवति। तस्मिन् अर्थे च प्रत्ययः भवति इत्याशयः। सूत्रार्थं मनोरमायाम् एकवारं पुनः पश्यामः। तत्र एवमस्ति, पश्यतु। अत्र स्थानान्ताद् सस्थानेन इत्यस्य विवरणं तुल्येन इति शब्दात् अर्थवत् इति लभ्यते। तुल्यरूपेण अर्थेन यदि स्थानान्तं शब्दस्वरूपम् अर्थवत् भवति तदा स्थानान्तात् छो वा स्यादित्यर्थः। छो वा स्यादि च प्रत्ययः विकल्पेन भवति इत्यर्थः। पित्रातुल्यः पित्रातुल्यः इति पितृस्थानीयः इत्यर्थे पित्रातुल्यः इत्यर्थे किं भवति? पित्रातुल्यः इत्यत्रे पितृस्थानशब्दात् च प्रत्ययः भवति। पितृस्थानशब्दात् च प्रत्ययः भवति चेत् च प्रत्ययस्य इ आदेशः भवति। तर्हि पितृस्थान ईय इति रूपं भवति। पितृस्थान ईय इति तत्र पुनः यस्य इति च इति अकारलोपेन तत्र पितृस्थानीयः इति अर्थः इति भवति। पितुः इव स्थानम् अस्य, स एव पितृस्थानीयः। पितुः एव स्थानम् अस्य इति स एव पितृस्थानीयः इत्यर्थः। तत्र सस्थानेन किम् इति दलप्रयोजनं पृच्छति। तुल्यता किमर्थं, तुल्यार्थत्वं किमर्थं वदति इति तदस्ति। तस्य कारणं किमस्ति? तत्र प्रत्युदाहरणं पश्यतु। गोः स्थानम् इति अस्ति। गोः यत्र स्थानं भवति, गोः स्थानम् इति तुल्यार्थकत्वं नास्ति। गोः निवासस्थानं, गौ यत्र तिष्ठति तत्स्थानम् इत्यर्थः भवति। तत्र स्थानशब्दस्य सस्थानत्वम् इति अर्थः नास्ति। तेन कारणेन तत्र अयं प्रत्ययः न भवेत् इति तस्य व्यावृत्तिनिमित्तं यदा सस्थानेतर
स्थानेषु सस्थानेतरप्रकरणेषु च प्रत्यय व्यावृत्ति निमित्तं सूत्रे सस्थानशब्दः प्रयुक्तः। गोः स्थानम् इति तावदेव तत्र वक्तव्यमस्ति। अनुगादिनः ष्ठक् इति अनुगादिनष्ठक् इति अग्रिमं सूत्रम्। अनुगादिनष्ठक् अनुगादिनः के? अनुगादिनः इत्युक्ते ये पृष्ठतः कथयन्ति ते अनुगादिनः। तत्र अनुगादिकः इत्युच्यते। अनुगादिकः यथा तद्दिने अपि अहम् उक्तवान् आसम्। अनुगादिकः इत्युक्ते यदा अन्यस्य विषये अन्यं प्रति पृष्ठतः कथयति, पुरतः सम्यक् वदति। पुरतः वदति ओ भवान् ज्येष्ठः श्रेष्ठः इत्यादिकं वदति, पृष्ठतः गत्वा वदति स विजयकुमार महोदयः महामूर्खः अस्ति इति वदति, सः अनुगादिकः। तादृशजनाः भवन्ति अनुगादिकः इति। पुरतः बहु नवनीतं स्थापयति। तर्हि तादृशाः जनाः अनुगादिकः इति तेषां। तदेव अनुगादिनः ठक् इति प्रत्ययः भवति। अनुगादि अनुगादिन् इति शब्दः। अनुगादिन् गाद गद व्यक्तायां वाचि इति धातुः अस्ति। इदानीं वयं धातुपाठं धातूनाम् अभ्यासं कुर्मः कृदन्तप्रकरणे। यथेष्टं धातवः भवन्ति। तत्र नवीन धातवः वयं न श्रुतवन्तः, तादृशाः धातवः भवन्ति। मम तस्य प्रिपरेशन् आरब्धमस्ति इदानीमेव। पुस्तकानि सर्वम् आनीतवान्, सर्वमस्ति। अनन्तरम् अस्मिन् रविवासरात् आरभ्य मम कुमारसम्भवस्य अपि आरम्भः अस्ति। प्रतिदिनं प्रातःकाले 6:30 कुमारसम्भव महाकाव्यस्य प्रथमसर्गस्य पाठनम् इदानीम् अस्ति। यदि निरञ्जन भवान् इच्छति चेत् आगन्तुं शक्नोति। एतस्याः तस्मिन् समये वर्गः अस्ति इति मन्ये, व्याकरणम्। अस्तु, तर्हि अनुगादिनः इति अस्ति। अनुगादिनः ठक्। अनुगादिन् इति शब्दात् तत्र किमस्ति? अनुगादिन् इति शब्दात् मनोरमायां किमपि दत्तं वा इति पश्यामः। अन्यथा सामान्यार्थः तत्र विशेषतया किमपि स्वार्थे इति शेषः आमादयः प्राङ्मयटः इत्युक्ते ठकादयः नित्या एव प्रत्ययाः। कारण केचन प्रत्ययाः नित्यप्रत्ययाः सन्ति इति अस्माभिः उक्तं। कारण महाविभाषा अस्ति चेदपि तत्र कुत्रचित् तथा न भवति इति। तर्हि तत्र सूत्रस्य विशेषतया अर्थः अनुगादि शब्दात् स्वार्थे तत्र किमस्ति? स्वार्थे अनुगादिन् शब्दात् स्वार्थे ठक् प्रत्ययः स्यात् इत्यर्थः। अनुगादिन् शब्दात् स्वार्थे ठक् प्रत्ययः स्यात्। अनुगदति इति अनुगादि, अनुगदति इति अनुगादि, स एव आनुगादिकः। तर्हि अनुगादिन् इति मूलशब्दः, अनुगदति इत्यर्थे अनुगादिन् इति मूलशब्दः, तस्मिन्नेव अर्थे स्वार्थे अनुगदति, अनुगादि एव अनुगदगादिकः। तत्र ठक् प्रत्ययः भवति, ठक् प्रत्ययस्य इक आदेशः भवति, तदनन्तरं टि लोपः भवति। तर्हि अनुगादिक इति शब्दः भवति। अनुगदति इति अनुगादिन्। अनुगदति इति गदति इत्युक्ते वदति इत्यर्थः। एवं गदति यदा भवन्तः एषः शब्दः आकाशवाण्याः वार्तायां सर्वदा श्रूयते, न्यगादि इति वदन्ति ते, सर्वदा वदन्ति न्यगादि इति, न्यगादि इति। निशेषेण न्यगादीत् अपि उक्तवान् इत्येव अर्थः। एवं मन्त्रिः न्यगादीत् एवं वदति, प्रधानमन्त्री एवं न्यगादीत् इति एवम्। अस्तु, अनुगादिनः ठक् इति। तदनन्तरं पुनः अग्रिमं सूत्रमस्ति विसारिणो मत्स्ये इति अग्रिमं सूत्रम्। विसारिणो मत्स्ये, विसारिणो मत्स्ये इत्युक्ते मत्स्ये अर्थे गम्यमाने इति। मत्स्ये इत्युक्ते यत्र मत्स्यार्थः गम्यमानः भवति तत्र अण् इति तत्र अनुवर्तते, अण् इति अनुवर्तते। अणिनुणः इति सूत्रम् आगतमस्ति। तत्र अणिनुणः इति सूत्रं 15तमं सूत्रं। तत्र अणिनुणः इति सूत्रम् अहं पश्यामि तद् वेदसम्बन्धी स्यात् अथवा केनापि तथा स्यात्, अहं न सामान्यम् इदानीं न स्मरामि, परन्तु तत् सूत्रम् अत्र इदानीम् उल्लिखितं नास्ति। तस्य सूत्रम् आचार्येण अस्मिन् प्रकरणे स्किप् कृतमस्ति।
अणिनुणः इति तद् 5 4 15 इति सूत्रमस्ति। भवन्तः पश्यन्तु अत्र अनुगादिनष्टक अनन्तरं त्रयोदश सूत्रानन्तरं चतुर्दश अनन्तरं पञ्चदश इति सूत्रद्वयं तत्र नास्ति, साक्षात् पुनः षोडशतमं सूत्रमस्ति। तर्हि विसारिणो मत्स्ये, विसारिणो मत्स्ये इति अस्ति। मत्स्ये अर्थे गम्यमाने तत्र किं भवति, अण् प्रत्ययः भवति। कस्मात् शब्दात्, विसारि इति शब्दात् विसारिन् इति शब्दः भवति। विसारिन् इति शब्दात् अणिनुणः इति पूर्वसूत्रात् अण् इति अनुवर्तते। मत्स्ये विद्यमानात् विसारिन् शब्दात् स्वार्थे स्वार्थे अण् स्यात् इत्यर्थः। स्वार्थे अण् स्यात् इत्यर्थः। किमस्ति तत्र विसारिणः मत्स्ये इति। विसारिणः मत्स्ये इत्यस्य अर्थः, सूत्रार्थः भवति मत्स्ये विद्यमानात् विसारिन् शब्दात् स्वार्थे अण् स्यात् इत्यर्थः। अण् स्यात् इत्यर्थः। वैसारिण इति रूपं भवति। वैसारिण विसारिन् इति शब्दः, विसारिन् शब्दात् अण् प्रत्ययः भवति। अण् प्रत्ययः भवति चेत् तत्र किं भवति, एवं विसारी, विसारी इति यदा हिंदी भाषायां विचरण इति अर्थः अस्ति, एवं यथेष्टं स्वेच्छया सञ्चरति इति विसारी इत्यर्थः। परन्तु मत्स्ये अर्थे भवति अण् प्रत्ययः। तत्र वैसारि इति शब्दः, वै विसारिन् अण् आदिवृद्धि, वैसारिन् आ वैसारिण, नकारस्य णत्वे वैसारिण, वैसारिणः इति रूपं भवति। वैसारिणः मत्स्ये किमिति, यदि स्वच्छन्दं विचरति देवदत्तः चेत् वैसारिणः देवदत्तः इति प्रयोगः न भवति, विसारी देवदत्तः इति भवति। तत्र अण् प्रत्ययः न भवति। एतत् केवलं मत्स्यविवक्षायां, मत्स्ये अर्थे विद्यमाने सति अयं प्रयोगः भवति। तथा अस्ति। तदनन्तरं पुनः अग्रिमं सूत्रम् अस्ति, संख्यायाः क्रियाभ्यावृत्तिगणने कृत्वसुच् इति प्रत्ययः। कृत्वसुच् विषये वयं पूर्वं पठितवन्तः। कुत्र? कारकप्रकरणे। कारकप्रकरणे अपि एषः विषयः आगतः अस्ति। तत्र किं षष्ठी विभक्ति सन्दर्भे वैकल्पिक षष्ठी अनन्तरं सप्तमी अहनि अह्नः पंचकृत्वो भुङ्क्ते इत्यादि प्रयोगः तत्र दत्तः अस्ति। सूत्रं किमस्ति स्मरति वा? संख्यायाः क्रियाभ्यावृत्तिगणने कृत्वसुच् इति अस्ति। कृत्वर्थप्रयोगे तथा अस्ति सूत्रं। किमस्ति? अस्तु, तत्र अभ्यावृत्तिः जन्म इत्यर्थः सूत्रे। अभ्यावृत्तिः जन्म, अभ्यावृत्तिः इति क्रियाजन्म। क्रियाजन्मगणनवृत्तेः कतिवारम् एका क्रिया वारं वारं भवति इति अभ्यावृत्तिः भवति तत्र। तदेव क्रियाजन्म। अभ्यावृत्तिः इति जन्म इत्युक्ते यदा भोजनक्रिया भुङ्क्ते, एकवारं भुङ्क्ते, द्विवारं भुङ्क्ते, त्रिवारं भुङ्क्ते, चतुर्वारं भुङ्क्ते, पञ्चवारं भुङ्क्ते इति अभ्यावृत्तिः। तत् सूत्रं वदतु भो। कृत्वर्थप्रयोगे कृत्वर्थप्रयोगे कालेधिकरणे। काले अधिकरणे। कृत्वर्थप्रयोगे काले अधिकरणे। स्मृतवान्। तर्हि तत्र एवमस्ति, अभ्यावृत्ति नाम जन्म। जन्म इति एकस्याः क्रियायाः वारं वारम् एकां क्रियां करोति इति क्रियायाः जन्म। क्रियाजन्मगणनवृत्ति अर्थात् एका क्रिया, तस्याः गणना यदा भवति, यदा भुङ्क्ते, उदाहरणम् एकवारं, द्विवारं, त्रिवारं, चतुर्वारं, केचन महारथिनः सन्ति ते पञ्चवारमपि भोजनं कुर्वन्ति। तादृशानां विषये उच्यते अत्र। क्रियाजन्मगणनवृत्तेः संख्याशब्दात्,
संख्याशब्दः कस्मिन् अर्थे भवेत्? क्रियाजन्मगणनवृत्ति भवति, अर्थात् क्रियायाः जन्मगणनं भवति, कतिवारम् एका क्रिया अभवत् इति गणना भवति। तस्मिन् अर्थे प्रयुज्यमाने संख्याशब्दे तस्मिन् अर्थे प्रयुज्यमानात् संख्याशब्दात् स्वार्थे कृत्वसुच् प्रत्ययः भवति। कृत्वसुच् प्रत्ययः च चकारः इत्यस्ति, उकारः उच्चारणार्थः भवति। कृत्वस् इति अवशिष्यते। कृत्वस् इति अवशिष्यते। सूत्रार्थः क्रियाजन्मगणनवृत्तेः संख्याशब्दात् स्वार्थे कृत्वसुच् स्यात् इति अर्थः। पञ्चकृत्वः भुङ्क्ते इति उदाहरणम्। पञ्चकृत्वः भुङ्क्ते इति। पञ्चकृत्वः भुङ्क्ते इत्युक्ते कः अर्थः? पञ्चकृत्वः भुङ्क्ते इति पञ्चवारं भोजनं करोति इत्यर्थः। तर्हि कृत्वसुच् मध्ये चकारः इत्यस्ति, उकारः उच्चारणार्थः अस्ति। तत्र एवमस्ति, कृत्वार्थानाम् अव्ययत्वम् अस्ति। कृत्वार्थाः अव्ययाः, तर्हि अव्ययशब्दः एषः। अव्ययशब्दः एषः इति पञ्चत्वसङ्ख्याकोत्पत्तिविशिष्टा भोजनक्रिया इत्यर्थः। तत्र एवमस्ति, तत्र सूत्रार्थः एव एतस्य शब्दबोधः एवमस्ति। पञ्चत्वसङ्ख्याकोत्पत्तिविशिष्टा भोजनक्रिया इति, अर्थात् पञ्चवारं भोजनं करोति इति सरलया भाषया। पञ्चवारम् एकदिनं भोजनं करोति इति यदा पेण्डेमिक् काले भवन्तः अपि एतत् कदाचित् तदेव कुर्युः। यदा यदा लाक्डौन् भवति चेत् अन्यत् किं कार्यमस्ति, टैम् पास् किं करणीयमस्ति, भोजनं करणीयम्। अहं सम्यक् कृतवान्। तत्र संख्यावुत्पत्तिविशिष्टा भोजनक्रिया इति अर्थः। अस्तु, तत्र वारं वारं तद् भवति इति तत्र अभ्यावृत्ति। आवृत्ति इति वयं जानीमः खलु। वृत्ति, आवृत्ति, अभि आवृत्ति इति अभ्यावृत्ति इति अस्ति। वृत्ति, आवृत्ति, अभ्यावृत्ति। तत्र तदनन्तरं पुनः किम् अस्ति? तिन् प्रत्ययान्तः शब्दः एषः। अस्तु, प्रक्रिया तु स्पष्टमस्ति। पञ्चन् इति शब्दात् कृत्वसुच् कृत्वस् इति अवशिष्यते। तत्र नकारस्य लोपः, नलोपप्रातिपदिकान्तस्य। पञ्चकृत्वस् इति प्रातिपदिकं। तस्मात् सुप्रत्ययः, सुप्रत्ययस्य अव्ययमिति अव्ययात् अप्सुपः इति सुप्रत्ययस्य लोपः। तदनन्तरं पञ्चकृत्वस् इति सकारस्य ऋत्वे विसर्गे पञ्चकृत्वः इति रूपं भवति। पञ्चकृत्वः भुङ्क्ते इति तत्र सन्धिः भवति चेत् पञ्चकृत्वो भुङ्क्ते इति रूपं भवति। यत्र संख्यातिरिक्तं भवति तत्र संख्या इति किमर्थम् इति प्रश्नः। संख्यायाः अभ्यावृत्तिगणने इति किमर्थम् इति। संख्याशब्दः गणने वृत्तिः संख्याशब्दानामेव इति किमर्थम् इति। तत्र अन्यथा संख्या नास्ति चेदपि बहुवारं भोजनं कृतवान्, भूरिवारं भोजनं कृतवान् इत्यादि प्रयोगः भवति। तत्र गणनामेव कर्तुं न शक्नोति, तादृशाः जनाः अपि सन्ति। भूरिशब्दः बहुशः बहुशब्दपर्यायः। यदा भूरिवारान् भुङ्क्ते इति भवति, तर्हि भूरि कृत्वा भुङ्क्ते इति न भवति। किमर्थं? तत्र संख्या नास्ति। संख्या यत्र भवति तत्रैव अयं प्रयोगः अस्ति। यदा केवलम् एवं बहु, भूरि इत्यादि शब्दानां प्रयोगः यत्र भवति, भूरिवारं, बहुवारम् इत्यादि स्थानेषु कृत्वसुच् प्रत्ययस्य व्यावृत्तिनिमित्तं सूत्रे संख्याशब्दस्य प्रयोगः कृतः इति। भूरिवारान् भुङ्क्ते इति तस्य प्रत्युदाहरणं। तर्हि भूरिशब्दात् अनेन कारणेन भूरिशब्दात् किं न भवति? भूरिशब्दात् कृत्वसुच् प्रत्ययः न भवति इत्यर्थः इति तस्य सूत्रस्य विवरणम्। द्वित्रिचतुर्भ्यः स्विच्
पूर्वोक्तसूत्रस्य अपवादात्मकं सूत्रम् एतत्। द्वित्रिचतुर्भ्यः सुच् कृत्वसुचः अपवादः एषः इति अस्ति। कृत्वसुचः अपवादः, कृत्वसुचः अपवादः अस्ति। तर्हि तत्र किमस्ति? द्वि त्रि चत्वारि चतुर इति शब्देभ्यः क्रियाभ्यावृत्तिगणने किं भवति? सुच् प्रत्ययः भवति। कृत्वसुच् न भवति, सुच् प्रत्ययः भवति। केभ्यः शब्देभ्यः? द्वि त्रि चतुर एतेभ्यः शब्देभ्यः। द्वि त्रि चतुर इत्येतेभ्यः शब्देभ्यः किं भवति? सुच् प्रत्ययः भवति। सुच् प्रत्ययः इत्युक्ते तत्र किं भवति? सुच् प्रत्ययः नाम तत्र किं किं करोति? तत्र संख्यायाः क्रियाभ्यावृत्तिगणने इति अत्र अनुवृत्तिः अस्ति। तद्धिताः इति ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति सर्वं भवति। तत्र द्वि त्रि तथा चतुर इति शब्देभ्यः क्रियाभ्यावृत्तिगणने इत्येव शुचि इति तत्र चकारः इत् उकारः उच्चारणार्थः पूर्ववद् अव्ययत्वम् इति सर्वनियमाः यथापूर्वं तत्र उक्तमस्ति। मनोरमं पश्यतु क्रियाभ्यावृत्तिगणने इत्येव शुचि चकारः इत् उकारः उच्चारणार्थः पूर्ववद् अव्ययत्वं। तत्र सूत्रार्थः कथं भवति? तत्र द्विः द्वि त्रि चतुर एतेभ्यः संख्यावाचकेभ्यः क्रियाभ्यावृत्तिगणने अर्थे गम्यमाने स्वार्थे सुच् प्रत्ययः स्यात् इति सूत्रार्थः। कृत्वा सुच् इतः इत्यस्य अपवादः अस्ति। पुनरेकवारं सूत्रार्थः द्वि त्रि चतुर एतेभ्यः संख्यावाचि शब्देभ्यः क्रियाभ्यावृत्तिगणने अर्थे गम्यमाने स्वार्थे सुच् प्रत्ययः स्यात् इत्यर्थः। उदाहरणं द्विः भुङ्क्ते इति उदाहरणं। द्विः भुङ्क्ते, त्रिः भुङ्क्ते इत्यादि उदाहरणं। तर्हि द्विः भुङ्क्ते इत्यस्य कथं भवति? द्वि इति संख्यावाचकशब्दः द्विवारं भोजनं करोति, द्विवारं भुङ्क्ते इत्यर्थे द्वि सुच्। द्वि सुच् स्थिते तत्र चकारः इत्संज्ञकः, उकारः इत्संज्ञकः, तदनन्तरं पुनः तत्र द्विस् इति भवति प्रातिपदिकं। द्विस् इति प्रातिपदिकं भवति। द्विस् इति प्रातिपदिकं भवति चेत् ततः किं भवति? सुप्रत्ययः, सुप्रत्ययस्य पुनः लुक् लोपः, द्विस् तस्य सकारस्य रुक्ते विसर्गे द्विः इति रूपं भवति। एवं त्रिवारं भुङ्क्ते, त्रिवारं भुङ्क्ते इत्यर्थे, त्रिवारं भुङ्क्ते इत्यर्थे त्रिशब्दात् सुच् प्रत्ययः त्रिस् इति भवति। त्रिस् इत्यस्य सकारस्य रुक्ते विसर्गे त्रिः इति रूपं भवति। त्रिः इति रूपं भवति। चतुर इति शब्दः भवति। चतुर इति शब्दात् सुच् प्रत्ययः भवति। चतुर इति चतुरस् इति तत्र भवति। चतुरस् तत्र चातुर तत्र रात्सस्य इति एकं सूत्रमस्ति। रात्सस्य इति वयं सन्धिविषये पठितवन्तः। तेन रेफात् परवर्ती सकारस्य लोपः भवति। तेन किं भवति? चातुर इत्यस्मात् परस्य सकारस्य लोपः भवति। तर्हि चतुर इत्येव भवति। पुनः रेफस्य विसर्गे चतुः इति रूपं भवति। चतुः भुङ्क्ते इति प्रयोगः भवति। एवं द्विः भुङ्क्ते, त्रिः भुङ्क्ते, चतुः भुङ्क्ते इति एवम् उदाहरणानि। एकस्य सकृच्च इति अग्रिमं सूत्रम्। यदा एकवारं भुङ्क्ते इत्यर्थे एकशब्दः, एकशब्दस्य सकृत् इति आदेशविधायकं सूत्रम् एतत्। वयं वदामः न सकृत् इति, एकवारम् इत्यर्थे सकृत् इति प्रयोगः। सकृत् इति प्रत्ययः। एकस्य सकृत् च
इति त्रिपदं सूत्रम् एकस्य सकृत् च इति त्रिपदं सूत्रं तत्र किं किं भवति सुच् प्रत्ययः अनुवर्तते चकारग्रहणेन सुच् प्रत्ययः भवति एक इत्यस्य स्थाने सकृत् इति आदेशः भवति तदेव तत्र अनुवृत्तिं पश्यामः सुच् अभ्यावृत्ति अत्र नास्ति क्रियागणने इत्येव अस्ति कारणं तत्र एकवारमेव अस्ति एकवारम् अस्ति चेत् अभ्यावृत्तिः नास्ति यदा एक अधिकं भवति चेदेव क्रियायाः जन्म भवति अन्यथा तु एकवारमेव अभ्यावृत्तिः नास्ति तर्हि तत्र क्रियागणने इति अनुवर्तते तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इत्यादि सर्वं भवति तत्र सूत्रार्थः तु किमस्ति सूत्रार्थः सकृत् इत्यादेशः स्यात् एकस्य क्रियागणने अर्थे गम्यमाने सकृत् इत्यादेशः स्यात् चकारग्रहणेन सुच् प्रत्ययः अपि स्यात् सकृत् भुङ्क्ते इति प्रयोगः सकृत् भुङ्क्ते इति सकृत् भुङ्क्ते तत्र सकृत् इति एकवारं भुङ्क्ते इत्यर्थे एकशब्दस्य स्थाने अनेन सूत्रेण सकृत् आदेशः तस्मात् स्वार्थे सुच् प्रत्ययः च तर्हि सकृत् इति तिष्ठति चेत् संयोगान्तस्य लोपः इति सूत्रेण सकारस्य लोपः भवति सकृत् इति अवशिष्यते सुचः लोपः सुच् इति अन्तिमसकारः तत्र अत्र केवलं क्रियागणनमेव अर्थः भवति अभ्यावृत्ति अर्थः नास्ति अस्तु तर्हि एकवारं भुङ्क्ते इत्यर्थे सकृत् भुङ्क्ते सकृत् पठति सकृत् कार्यं एतत् सर्वं यत्किमपि तत्र केचन प्राचीनानाम् आचार्याणां मते तत्र एवमस्ति संयोगान्तस्य लोपविषये कुत्रचित् किञ्चित् विवादः अस्ति केषाञ्चन आचार्याणां मते तत्र सुप्रत्ययस्य लोपः कृत्वसुच् इति सु अस्ति खलु स इत्यस्य लोपः संयोगान्तस्य लोपेन न भवति तत्र हल्ङ्याभ्यो दीर्घासुतिस्य पृक्तं हल् इति सूत्रेण इति केचन वदन्ति तस्य निषेधं करोति आचार्यः हल्ङ्याभ्यो इति न तु हल्ङ्याप् इति हल्ङ्याभ्यो दीर्घासुतिस्य पृक्तं हल् इति सूत्रेण नास्ति एतत् तत्र किं भवति तत्र वस्तुतः संयोगान्तस्य तेषां दृष्ट्या संयोगान्तस्य लोपः इति सूत्रं तत्र असिद्धमस्ति इति ते कथयन्ति परन्तु तन्मतं सिद्धान्तकौमुदीकारस्य अनुमतं नास्ति सः वदति तथा नास्ति हल्ङ्याभ्यो दीर्घासुतिस्य पृक्तं हल् इति सूत्रेण न भवति अभैसीद् इत्यत्र सिचः एव सुचः अपि तदयोगात् सिचः इव सुचः अपि तदयोगात् यदा एवमस्ति तत्र हल्ङ्याभ्यो दीर्घासुतिस्य पृक्तं हल् इत्यत्र सु ति सि इति विभक्तिघटक सकार तकार सकारादीनां लोपः अस्ति सर्वेषां सकार तकार सकारादीनां लोपः तत्र नास्ति तत्र तु केवलं सि तत्र किं किम् अस्ति सु ति सि इत्येतेषामेव भवति अन्येषां न भवति तेन कारणेन अभैत्सीद् इत्यत्र तत्र सि सकारः अस्ति तद् सिच् अस्ति सु नास्ति अथवा सि नास्ति तेन कारणेन तस्य लोपः न जातः यदि हल्ङ्याभ्यो दीर्घाद् इति सूत्रस्य सर्वत्र लोपः भवति सु ति सि इति विहाय अन्य प्रत्यय घटकसकारस्य अपि भवति चेत्
तत्र अभैसीद् इत्यत्र भवितुम् अर्हति स्म, परन्तु तत्र तथा न दृश्यते। तत्र लोपः तेन कारणेन नास्ति अभैसीद् इत्यत्र। तर्हि ततः किम् अवगन्तव्यं, तत्र सु ति सि इत्येतेषां सह साहचर्ये वर्तमान स त इत्यादीनां लोपः भवति, इत्यनयोः लोपः भवति, न तु अन्येषाम्। अत्र तु सुच् प्रत्ययः, सुच् प्रत्ययः न तु सि अस्ति, न तु सु अस्ति, सुप्रत्ययः अस्ति, न तु ति प्रत्ययः अस्ति। तेन कारणेन अत्र तद् भवितुं न अर्हति इति आचार्यस्य मतं। तर्हि तस्मात् संयोगान्तस्य लोपः इत्येव मतं कस्य, सिद्धान्तकौमुदीकारस्य इति। तत्र अभैसीद् इत्यत्र सिचः इव सुचः अपि तदयोगात् इति। यदा अभैसीद् इत्यत्र सिच् इत्यस्य योगः नास्ति, तत्र लोपः नास्ति, तद्वत् अत्र सुचः अपि लोपः न भवति तदयोगात् इति सूत्रस्य विवरणम्। एकस्य सकृच्च इति सूत्रम् अत्र समाप्तम्। विभाषा अविप्रकृष्टकाले इति अस्ति। एवमस्ति, विभाषा बहोः धा अविप्रकृष्टकाले इति। विप्रकृष्टः कालः इत्युक्ते किञ्चित् अनन्तरकालः इत्यर्थः। विप्रकृष्टः कालः। अविप्रकृष्टकालः इत्युक्ते आसन्नकालः इत्यर्थः। अविप्रकृष्टः आसन्नः, अविप्रकृष्टः आसन्नः। अविप्रकृष्टकालिक क्रियाभ्यावृत्तिगणनवृत्तेः बहुशब्दात् धा प्रत्ययः वा स्यात्। विकल्पेन धा प्रत्यय विधायकं सूत्रम्। यदा एकस्मिन् दिने कंटिन्यूअस निरन्तरम् एकवारं भोजनं करोति, किञ्चित् कालानन्तरं सत्वरं पुनः भोजनं करोति, एवं गणना एव न, बहुधा भुङ्क्ते इति प्रयोगः। बहुधा भुङ्क्ते इति, बहु कृत्वा भुङ्क्ते इत्यपि भवति। बहुधा भुङ्क्ते, बहुधा दिवसस्य भुङ्क्ते इति प्रयोगः। तत्र किमस्ति, आसन्नकाले भोजनं करोति, आसन्नकाले अर्थात् सत्वरं सत्वरं तत्र एकदिनमेव बहुवारं भोजनं करोति इत्यर्थः। तदेव तस्मिन् अर्थे बहुशब्दात् धा इति प्रत्ययः भवति। धा इति प्रत्ययः भवति। तदेव मनोरमां पश्यतु। पश्यतु, अविप्रकृष्टकालिक क्रियाजन्मगणनवृत्तेः बहुशब्दात् धा प्रत्ययः वा स्यात्। पक्षे कृत्वसुच् बहुधा बहुकृत्वो वा दिवसस्य भुङ्क्ते। दिवसे प्रातः संगवाद्यव्यवहितकालिकोत्पत्तिविशिष्टा भोजनक्रिया इत्यर्थः। तत्र एवमस्ति, प्रातः संगवाद्यव्यवहितकालिकः। तत्र मम तु तस्मिन् विषये तु न सम्यक् न मया न ज्ञातं तद्। अस्तु, प्रातःकालतः आरभ्य सम्यक् भोजनं करोति इति, शीघ्रं शीघ्रं प्रातःकालतः इत्यर्थे दिवसस्य बहुधा भुङ्क्ते इति प्रयोगः। यदा कुत्रापि किं भवति, तत्र तत्र अस्ति खलु, यदा यदा एवमस्ति, तत्र मध्ये एतत् नास्ति, तत्र मध्ये कोऽपि अवच्छेदः नास्ति। प्रातःकालतः सः एतदेव निरन्तरं तस्य कार्यम् एतदेव अस्ति इत्यर्थः। मध्ये कापि समस्या न भवति। बहुधा इति शब्दः, बहुशब्दात् धा इति प्रत्ययः, बहुधा इति प्रयोगः भवति। बहुधा दिवसस्य भुङ्क्ते, बहुधा दिवसस्य भुङ्क्ते इति प्रयोगः। तत्र एवमस्ति, तत्र वैकल्पिकं रूपं, तेन कारणेन कृत्वसुच् भवति चेत् बहु कृत्वा इति प्रयोगः अपि भवति। आसन्नकाले किं, बहु कृत्वा मासस्य भुङ्क्ते,
बहु कृत्वा मासस्य भुङ्क्ते तत्र एवमस्ति बहु कृत्वा मासस्य भुङ्क्ते इत्यत्र मासस्य मासे बहुवारं भोजनं करोति इति अस्ति निरन्तरं नास्ति दिने नास्ति दिने भिन्नम् अस्ति मासे भिन्नम् अस्ति तत्र किमस्ति आसन्नत्वं नास्ति आसन्नकालत्वं नास्ति अप्रविकृष्टत्वं नास्ति तत्र तत्र करोति भोजनं परन्तु मासे कदाचित् इति तथा अस्ति तेन कारणेन तत्र अयं प्रयोगः न मासस्य बहु कृत्वा भुङ्क्ते इति अस्ति तत्र आसन्नकालत्वं नास्ति इति तावत्पर्यन्तम् अस्ति इति विभाषा बहुर्धाव अप्रकृष्टकाले इति सूत्रम् बहु कृत्वा मासस्य तावत्पर्यन्तमेव अस्ति खलु